नारायणि नमस्तुते। शङ्खचक्रं गदा सङ्गं गृहीतं परमायुधे प्रसिद्धं वैष्णवी रूपे नारायणि नमस्तुते। गृहीतचक्रं महाचक्रे दस्ता धूतवसुन्धरे वराहरूपिणी शिवे नारायणि नमस्तुते। नृसिंहं रूपेणाग्रेणं हन्तु दैत्यान् त्रैलोक्यं त्राणसहिते नारायणि नमस्तुते। किरीटिनि महावज्रे सहस्रं नयनोज्ज्वले भूतप्राणहरिचन्द्रि नारायणि नमस्तुते। शिवदूति स्वरूपेण हतदैत्य महाबले घोररूपे महारावे नारायणि नमस्तुते। द्रष्टा करालवदने शिरमाला विभूषणे चामुण्डे मुण्डवदने नारायणि नमस्तुते। लक्ष्मी लज्जे महाविद्ये हत्य पृष्ठिपदे ध्रुवे महारात्रि महाविद्ये नारायणि नमस्तुते। मेधे सरस्वती वरे भूति पाठपितामसि नियेष्टेटं प्रसिद्धेशे नारायणि नमस्तुते। सर्वं स्वरूपे सर्वस्य सर्वशक्ति समन्विते भयभ्यस्त्राहिनं देवी दुर्गे देवी नमस्तुते। एतत्ते वदनं सम्यं लोचनं त्रयभूषितं पातुनं सर्वभीतिभ्यं कात्यायनि नमस्तुते। ज्वालं करालमत्तिग्रं मशेषासुरसूदनं त्रिशूलपातु नो भित्ते भद्रकाली नमस्तुते। हिनस्ति दट्यतेजासि स्वनेनापूज्यया जगत् सा घण्टा पातु नं देवी पापाभ्यो न श्रुतान्निवम्। असुरासृवसा पङ्क चर्चितस्ते करज्ज्वलः शुभाय खड्ग भवतु चण्डिके त्वा नता वयम्। रोगानशेषा न पहांसि तुष्टा दुष्टा तु कामान् सकलानभीष्टान् तोमाश्रितानान विपन्नराणा तोमाश्रिताश्रयन्ता प्रयान्ति। एतत्कृतजतक्रन्दनं त्वयाद्यं धर्मद्विष देवी महासुराणा रूपारणैक बहुधात्ममूर्ति कृताम्बिके तत् प्रकरोति कन्या विद्यासु शास्त्रेषु विवेकदीपे स्वाद्येषु वाक्येषु च का त्वदन्या ममर्थगर्तेति महान्धकारे विभ्रामयत्ते त्वत्तदेव विश्वो। रक्षासि ज्योतग्र विशास्य नागा यत्रारयो दस्यु बलानि जत्रो दावानलं यत्र तथापि मध्ये तत्रं स्थितासं परिभाषि विश्वं विश्वेश्वरित्वं परिभाषि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश्वरं भवती भवन्ति विश्वासयादे त्वयि भक्ति नम्रा देवी प्रसिद्ध परिपालय मोनिभीति नित्यं यथासुरपधाधुनैव सत्यं पापानि सर्वजगता प्रशमन्नयासु उत्पातपाकजनिताश्च महापसर्गा प्रणतान प्रसिद्धत्वं देवी विश्वार्तिहारिणि त्रैलोक्यवासिनामिद्धि लोकानां वरदां भवदेव्युवाच वरदाः सुरगणा वरं जन्म न सेच्छत तं पुनः प्रयच्छामि जगतामुपकारकं देवायुः सर्वबाधां प्रशमनं त्रैलोक्यशाखिलेश्वरी। एवमेव त्वया कार्यं मास्मे विना। नारायणि नमस्तुते। शङ्खचक्रं गदा सङ्गं गृहीतं परमायुधे प्रसिद्धं वैष्णवी रूपे नारायणि नमस्तुते। गृहीतचक्रं महाचक्रे दस्ता धूतवसुन्धरे वराहरूपिणी शिवे नारायणि नमस्तुते। नृसिंहं रूपेणाग्रेणं हन्तु दैत्यान् त्रैलोक्यं त्राणसहिते नारायणि नमस्तुते। किरीटिनि महाभद्रे सहस्रं नयनोज्ज्वले ब्रूतप्राणहरिचन्द्रि नारायणि नमस्तुते। शिवदूति स्वरूपेण हतदैत्य महाबले घोररूपे महारावे नारायणि नमस्तुते। द्रष्टा करालवदने शिरमाल विभूषणे चामुण्डे मुण्डवसने नारायणि नमस्तुते। लक्ष्मी लज्जे महाविद्ये हत्य पृष्टिपदे ध्रुवे महारात्रि महाविद्ये नारायणि नमस्तुते। मेधे सरस्वती वरे भूति पाठवितामसि नियेष्टेटं प्रसिद्धेशे नारायणि नमस्तुते। सर्वं स्वरूपे सर्वस्य सर्वशक्ति समन्विते भयभ्यस्त्राहिनं देवी दुर्गे देवी नमस्तुते। एतत्ते वदनं सम्यं लोचनं त्रयभूषितं पातुनं सर्वभीतिभ्यं कात्यायनि नमस्तुते। ज्वालं करालमत्तिग्रं मशेषासुरसूदनं त्रिशूलपातुनो भित्ते भद्रकाली नमस्तुते। हिनास्ति दक्ष्यते जासि स्वनेनापूज्यया जगत् सा घण्टा पातुनं देवी पापाभ्यो न श्रुतान्निवम्। असुरासु वसा पङ्क चर्चितस्ते करज्ज्वलः शुभाय खड्ग भवतु चण्डिके त्वा नताभयम्। रोगानशेषा न पहांसि दुष्टा दुष्टा तु कामान् सकलानभीष्टान् तोमाश्रितानान् विपन्नराणा तोमाश्रिताश्रयन्ता प्रयान्ति। एतत्कृतजतक्रन्दनं त्वयाद्यं धर्मद्विष देवी महासुराणा रूपाणनेक बहुधात्ममूर्ति कृताम्बिके तत् प्रकरोति कन्या विद्यासु शास्त्रेषु विवेकदीपे स्वाद्येषु वाक्येषु च का त्वदन्या ममर्थगर्तेति महान्धकारे विभ्रामयत्वे त्वत्तदेव विश्वो। रक्षासि जोतग्र विशास्य नागा यत्रारयो दस्यु बलानि जत्रो दावानलं यत्र तथापि मध्ये तत्रं स्थितासं परिभाषि विश्वं विश्वेश्वरित्वं परिभाषि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश्वरं भवती भवन्ति विश्वासयादे त्वयि भक्ति नम्रा देवी प्रसिद्ध परिपालय मोनिभीति नित्यं यथासुरपधाधुनैव सत्यं पापानि सर्वजगता प्रशमन्नयासु उत्पातपाकजनिताश्च महापसर्गा प्रणतान प्रसिद्धत्वं देवी विश्वार्तिहारिणि त्रैलोक्यवासिनामिद्धि लोकानां वरदां भवदिव्युवाच वरदाः सुरगणा वरं जन्म न सिद्ध्यत तं पुनः प्रयच्छामि जगतामुपकार।